हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 35तमं दिनं। तृतीयं सूत्रं ऋत्यकः इति सूत्रम्। अत्र पदद्वयं वर्तते, ऋति अकः। अत्र ऋति इति षष्ठी एकवचनान्तं रूपम्, अकः इति अपि ऋति इति सप्तमी एकवचनान्तं रूपं, क्षम्यताम्, अत्र सप्तमी एकवचनान्तं रूपम्, अकः इति षष्ठी एकवचनान्तं रूपं। पुनः इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मात् शाकल्यस्य तथा ह्रस्वः च एतानि पदानि अनुवर्तन्ते। पुनः प्रकृतिभावः प्रकृत्या इति अनुवर्तते। पुनः अचि इत्यपि तत्र अनुवर्तते। अत्र विवरणं पश्यामः। तत् ऋति इत्यनेन तत् ऋत् इति ऋत् तस्य सप्तमी एकवचनान्तं रूपं ऋति इति भवति। अतः कः अर्थः? ऋत् इत्यत्र तप्रकरणं कृतं वर्तते। तप्रकरणं कृतम् इत्यनेन तत्र ह्रस्वः एव ऋकारः गृह्यते। अतः ऋति इति सप्तम्या अस्ति इति कारणेन तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन तत् ऋकारात् अत्र ऋकारे परे इति अर्थः भवति। पुनः अकः इत्यत्र षष्ठी एकवचनान्तं रूपम्। अतः अत्र अक् वर्णस्य इति तत्र अर्थः भवति। अतः किम् उच्यते? अत्र अक् इत्यत्र अवर्णः, इवर्णः, उवर्णः, ऋवर्णः, लुवर्णः एते वर्णाः गृह्यन्ते। अत्र किम् उच्यते? यत्र अक्वर्णः ऋकारे परे भवति तत्र अक्वर्णस्य प्रकृतिभावः भवति, तथा ह्रस्वः अपि भवति इति अत्र अर्थः। अत्र उदाहरणमेकं पश्यामः। अत्र ब्रह्म ऋषिः इत्यत्र ब्रह्म इत्यत्र अकारः, ऋषिः इत्यत्र ऋकारः। अत्र अक्वर्णः ऋकारात् पूर्वं वर्तते, अतः तस्य अकारस्य ह्रस्वादेशः भवति। ततः परं तत्र प्रकृतिभावः अपि भवति, तेन ब्रह्मऋषिः इति रूपम्। पुनः अयं नियमः विकल्पेन भवति इति कारणेन तत्र ब्रह्मर्षिः इत्येवं तत्र इको एनच्य तत्र कार्यं भवति। इको एनच् न तत्र भवति, गुणसन्धिः। तथा अग्रे सप्तऋषिः इत्यत्रापि सा एव स्थितिः। अत्रापि अकारः ऋकारे परे भवति, तेन तत्र अकारस्य ह्रस्वादेशः भवति। ततः परं तत्र प्रकृतिभावः भवति, पुनः तत्र सन्धिः न भवति। अतः सप्तऋषिः तथा सप्तर्षिः एवं रूपद्वयं तत्र भवति। अत्र एकं स्मर्तव्यम्। अत्र ब्रह्मऋषिः इत्यत्र तथा सप्तऋषि इत्यत्र उभयत्रापि ह्रस्वः एव अकारः अस्ति। तत्र ह्रस्वादेशः भवति वा न वा इति प्रश्नः आयाति। तत्र उत्तरं तु तत्र ह्रस्वः वा भवतु दीर्घः वा भवतु, तत्र ह्रस्वादेशः अवश्यं भवति इत्येव उत्तरम्। अत्र यद्यपि ब्रह्मऋषिः इत्यत्र ब्रह्म इत्यत्र ह्रस्वः अकारः अस्ति, अनेन सूत्रेण पुनः ह्रस्वकारस्य पुनः ह्रस्वकारः आदेशः भवति। सो इट् डजन्ट् तदत्र पूर्वं तत्र ह्रस्वकारः अस्ति, अतः पुनः ह्रस्वादेशः किमर्थः इति न चिन्तनीयम्। ह्रस्वकारस्य पुनः ह्रस्वादेशः अवश्यं भवति। ततः परं तत्र प्रकृतिभावः भवति, तेन तत्र सन्धिनिषेधः भवति, तथा चिन्तनीयम्। अस्तु, इदानीं तथा अग्रिम उदाहरणं पश्यामः। अत्र ऋति अकः इति उच्यते। अत्र अक्वर्णात् परं यत्र ऋकारः भवति तत्र अक्वर्णस्य प्रकृतिभावः भवति इति उक्तं खलु। अत्र अकार इकार उकार एतेषु यः कोऽपि वर्णः भवितुम् अर्हति। तत्र उदाहरणमेकं पश्यामः। तत्र मति
ऋषिः इत्यत्र इकारः वर्तते. इकारः अपि अक्वर्णः एव. ततः परं ऋकारः वर्तते. अत्रापि पश्यामः चेत् मति ऋषिः इत्यत्रापि मति तत्र ह्रस्वादेशः भवति. ततः परं प्रकृतिभावः भवति. तेन मतिर्ऋषिः इति रूपं तथा मत्तिर्षिः इत्यपि रूपं भवति. अत्र एकनिचि इति कार्यं. पुनः तत्र साधु ऋषिः इत्यत्रापि पुनः उकारः अपि अक्वर्णः. तत्रापि प्रकृतिभावः भवति. साधु ऋषिः इति तथा साध्वऋषिः इत्यपि रूपं भवति. अन्यदेकम् उदाहरणं पश्यामः. पितृ ऋषिः इत्यत्र पितृ तत्र ऋकारः अपि अक्वर्णः एव. अतः तत्र पुनः प्रकृतिभावः भवितुम् अर्हति. तेन पितृ ऋषिः अथवा तत्र सवर्णदीर्घसन्धिः भवितुम् अर्हति. सवर्णदीर्घसन्धौ यदि दीर्घादेशः क्रियते तर्हि पितृकारः. यदि तत्र नरसिंह ऋकारः भवति तत्र पितृकारः इति रूपं भवति. एवं तत्र रूपत्रयम्, अन्यत्र रूपद्वयम्. एतानि उदाहरणानि दृश्यन्ते. अत्र एकं स्मर्तव्यम्. अत्र पूर्वस्मिन् सूत्रे अस्माभिः किं दृष्टम्? इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन इक्वर्णात् परं यत्र यत्र असवर्ण अच्वर्णः भवति तत्र ह्रस्वादेशः भवति इति उक्तम्. अत्र पश्यामश्चेत् मति ऋषिः, मत्तिऋषिः तथा साधु ऋषिः, साध्वऋषिः इत्यत्र अपि इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेनैव कार्यं कर्तुं शक्नुमः खलु. अत्र मति ऋषिः इत्यत्र अपि इक्वर्णः अस्ति. ततः परम् असवर्ण ऋकारः वर्तते. तत्र प्रकृतिभावः विकल्पेन भवितुम् अर्हति पूर्वतनसूत्रेण एव. तर्हि किमर्थं ऋत्यकः इति एतत् सूत्रं भवति इति पृष्टे सति अत्र यत्र यत्र अत्र पूर्वतनसूत्रे एकं वार्तिकम् अस्माभिः पठितं न समासे इति. पूर्वतनसूत्रं समासेषु न प्रवर्तते, परन्तु अत्र न समासे इति वार्तिकं न विद्यते. अतः समासेषु यत्र यत्र अक्वर्णः इत्युक्ते इक्वर्णः अक्वर्णः वा ऋकारात् पूर्वं भवति तत्र विकल्पेन रूपद्वयं भवितुम् अर्हति. अतः एव मतिर्ऋषिः, मत्तिऋषिः तथा साधुऋषिः, साध्वऋषिः एवं रूपद्वयं भवति. यदि एतत् सूत्रं न अभविष्यत् तर्हि किम् अभविष्यत्? तत्र मतिऋषिः इत्यत्र रूपद्वयं न भवति. एकमेव रूपं मत्तिऋषिः तथा साध्वऋषिः एवम् एकमेव रूपं भवति. अतः तत्र विकल्पेन रूपद्वयं भवति. समासेषु ऋकारे परे इति सूचयितुम् अत्र एतत् सूत्रम् अवतीर्यते. अत्र प्रश्नाः सन्ति वा? सप्तऋषिः समस्तपदम् अस्ति. सप्तानां ऋषीणां समस्तपदम्. आम् आम्, समस्तपदम्. नित्यं करणीयं न? किमर्थं? समस्तपदं न? न न न, अतः एव अत्र अयं नियमः भवति खलु. ऋत्यकः इत्यनेन निषेधः भवति तत्र प्रकृतिभावः. विकल्पेन अपि सन्धिः न भवति. न न न, एकं चिन्तनीयं, समासेषु सर्वत्र सन्धिः अवश्यं करणीयः एव, परन्तु अत्र पृथक् नियमः अस्ति इति कारणेन अत्र विकल्पः भवति. अस्तु महोदय, अत्र एव वैकल्पिकं कार्यम्. अन्यत्र सर्वत्र सन्धिः नित्यः भवति. अस्तु, वयम् एकवारं मूलपाठं पठामः. मय उयो वा इत्यत्र मयः परस्य उयः वः वा अचि अचिपरे उय् निपातस्य वकारादेशः भवति मै वर्णे परे इति तत्र उच्यते. तत्र उदाहरणं किम् उक्तम् इति वकारादेशे कृते किम् उक्तं, पक्षे किमु उक्तम् इति तत्र भवति. पुनः तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यत्र
पदान्ताः इकः ह्रस्वाः वा स्युः असवर्णे अचि असवर्णे अचि परे इक्वर्णानां ह्रस्वादेशः भवति पदान्ते इति तत्र अर्थः। पुनः तत्र ह्रस्वविधिसामर्थ्यात् न स्वरसन्धिः। अत्र किम् उच्यते, अत्र उदाहरणं पश्यामः। अत्र चक्री अत्र इत्यत्र चक्री अत्र इति ईकारस्य ह्रस्वादेशः भवति। तत्र ह्रस्वादेशः भवति, अतः तत्र स्वरसन्धिः अग्रे न भवति इति अत्र उच्यते। अत्र ह्रस्वविधिसामर्थ्यात् न स्वरसन्धिः इत्यनेन यदि तत्र ह्रस्वे कृते अपि तत्र यदि स्वरसन्धिः भवति तर्हि तत्र रूपं चक्री अत्र इति रूपं सिद्ध्यति। अतः तत्र ह्रस्वादेशः एव न करणीयः आसीत्। यदि ह्रस्वादेशः क्रियते तथा परं सन्धिः न भवति। यदि सन्धिः भवति चेत् तर्हि ह्रस्वादेशस्य व्यर्थता भवति इति सूच्यते। अत्र सावगम्यते इति मन्ये। यदि सन्धिकार्यं सर्वदा भवति इति स्वीकुर्मः चेत् ह्रस्वादेशः भवति वा न वा सर्वदा इकोयनचि इत्यनेन तत्र येनादेशः अवश्यं भवति। अतः ह्रस्वादेशः क्रियते इति कारणेन तत्र इकोयनचि इति इत्यस्य सन्धिकार्यस्य इत्युक्ते स्वरसन्धिकार्यस्य निषेधः इति अत्र व्याख्याने उक्तम्। अतः ह्रस्वविधिसामर्थ्यात् स्वरसन्धिः न भवति इति उक्तम्। पुनः पदान्ताः इति किम् इत्युक्ते गौर्यौ इत्यत्र गौरी इत्यस्य पदसंज्ञा नास्ति। अत्र औ इति सुप्रत्यययोजनं भवति। तत्र गौर्यौ इति रूपं भवति। यतः तत्र पदमध्ये अस्ति इति कारणेन तत्र प्रकृतिभावः न भवति। तत्र यनादेशः अवश्यं भवति, तेन गौर्यौ इति रूपम्। एतद् वयं दृष्टवन्तः। अचोरहाभ्यां द्वे एतत् सूत्रं वयम् अग्रिमकक्षायां पश्यामः। परन्तु तत्र कश्चन भागः वर्तते, न समासे इति कश्चन भागः वर्तते। एतत्तु अत्र भवेत्। इको असवर्णे शाकलस्य ह्रस्वश्च इत्यत्र न समासे इति भवति। अतः न समासे इत्यनेन वार्तिकेन तत्र वाप्यश्वः इति उदाहरणं तत्र भवति। पुनः ऋत्यकः इति तत्र ऋति परे पदान्ताः अक्वर्णाः प्राग्वत् भवन्ति इत्युक्ते प्रकृतिभावेन भवन्ति इति तत्र अर्थः। यत्र यत्र अक्वर्णः ऋकारात् पूर्वं भवति तत्र अक्वर्णस्य प्राग्वद्भावः भवति इति चेत् तत्र प्रकृतिभावः भवति इति उच्यते। अत्र प्राग्वत् इत्यनेन पूर्ववत् इको असवर्णे शाकलस्य ह्रस्वः इति प्राग्भावः, तत्र ह्रस्वः भवति तथा प्रकृतिभावः भवति, तथा अक्वर्णस्य अपि भवति इति तत्र उच्यते। तत्र उदाहरणं ब्रह्मर्षिः एवम् उदाहरणद्वयम्। अत्र एकस्य उदाहरणद्वयं, यतः तत्र वैकल्पिकं कार्यमिति कारणेन। पुनः पदान्तः इति किम्? अत्र एतत् उदाहरणं मया तत्र स्लैड् मध्ये लिखितम्। अस्तु, ऋच्छति इति एकं धातुरूपं वर्तते। ऋच्छति इति गत्यर्थे तथा अन्येषु अर्थेषु अपि भवति, परन्तु गत्यर्थे ऋच्छति इति रूपं भवति। अस्तु, ऋच्छति इति लट्लकाररूपं। लङ्लकारे कथं भवति इति चेत् तत्र अकारः प्लस् ऋच्छत् इति रूपं भवति। अकारः प्लस् ऋच्छत्। यत्र यत्र धातुरूपम् अजादिधातुरूपं भवति तत्र अडागमस्य आडागमः भवति इति वयं श्रुतवन्तः। यथा आ इच्छत् इत्यत्र आ इच्छत् इति दीर्घादेशः भवति। अतः दीर्घादेशेन आडागमः भवति, तेन आ प्लस् ऋच्छत् इति भवति। अत्र आ ऋच्छत् इत्यत्र आ इत्येतत्तु पदान्ते नास्ति। अत्र एकमेव पदम् आ ऋच्छत् इति। अतः यदि पदान्ते नास्ति इति कारणेन तत् ऋत्यकः इत्यनेन तत्र प्रकृतिभावः न भवति, तेन यथा सन्धिः तत्र भवति। अतः आर्च्छत् इति रूपम्।
आर्च्छत् इति अन्तिमं रूपं तत्र भवति, तदेव अत्र उक्तं वर्तते। अस्तु, दिस् इस् वाट् इट् इस् हियर् एक्चुअली। ऋतिपरे पदान्ताः गः प्राग्वत् वा भवन्ति। उदाहरणं ब्रह्मर्षिः, ब्रह्मर्षिः। पुनः पदान्ताः किम् आर्च्छत् इति उदाहरणं तत्र। And next, I think the last sutram in the Ach Prakaranam, is the last sutram. We'll see this sutram and the previous one, Achoraha Bhyam Dve, and these both sutrams we'll do it in the next session. सद्य वयं त्रीणि सूत्राणि वयं दृष्टवन्तः। मय उयो वा किं वो उक्तम् इति उदाहरणम्। इको सवर्णे शाकलस्य ह्रस्वश्च तत्र चक्री अत्र इति उदाहरणम्। ऋत्यकः इत्यत्र ब्रह्मर्षिः इति उदाहरणम्। एवं त्रीणि सूत्राणि वयं दृष्टवन्तः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।